दूसरा नाम कटवा देना। इदं दुर्वादरम् ॐ गणपति महीने पर अच्छा होता है। षोडशमातृकाभ्यो नमः। इदं दुर्वादरम् ॐ गणपति दुर्गाभ्यो नमः। ले लो। एतानि भगवान को नियम पालन करना पड़ेगा तब हम आपको नैवेद्यानि ॐ गणपते दुर्गा श्रीसहिता षोडशमातृकाभ्यो नमः। एकदमाचमनीयम् ॐ गणपते दुर्गा श्रीसहिता षोडशमातृकाभ्यो नमः। फूल ले लो। ॐ जयन्ती मङ्गलाकाले भद्रकाले कपालिनी दुर्गा समाधिराधात्री स्वाहा स्वाहा नमोऽस्तु ते पुष्पाञ्जलि। ॐ गणपते दुर्गा श्रीसहिता षोडशमातृकाभ्यो नमः। प्रणाम करो। गणपते दुर्गा श्रीसहिता षोडशमातृका प्रसीदा। अभी जिंदा और जल ले लो। एतानि वाद्यादि ॐ आत्मकुलदेवतायै नमः। कुलदेवता पर एतानि वाद्यादि ॐ आत्मकुलदेवतायै नमः। एतानि वाद्यादि ॐ आत्मकुलदेवतायै नमः। चन्दन ॐ आत्मकुलदेवतायै नमः। ॐ आत्मकुलदेवतायै नमः। ॐ आत्मकुलदेवतायै नमः। अच्छा। रंग होती है ना, सब कुछ नया ना। ॐ आत्मकुलदेवतायै नमः। इसके यहाँ दूसरा मिलेगा। देवतायै नमः। इदमक्षतम् आत्मकुलदेवतायै नमः। इदं पुष्पम् ॐ।